नमस्कार। प्रस्तुत है श्री अंगारक स्तोत्रम। जन्म कुंडली में स्थित मंगल ग्रह के कारण होने वाली पीड़ाओं का नाश करने के लिए यह स्तोत्र का पाठ अवश्यमेव करें। यह स्तोत्र का पाठ यदि मंगलवार के दिन किया जाता है तब यह स्तोत्र अत्यंत फलदायी माना गया है। आइए हम यह मंगल ग्रह का जो स्तोत्र है उनका 10 बार पाठ करेंगे। छोटा सा स्तोत्र है लेकिन फल बहुत बड़ा है। आइए पाठ का प्रारंभ करते हैं। अथ श्री अंगारक स्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अंगारकस्तोत्रं सम्पूर्णम्। श्री अंगारकस्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां। वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अंगारकस्तोत्रं सम्पूर्णम्। श्री अंगारकस्तोत्रम्। अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गोधरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गोधरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गोधरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्। श्री अङ्गारकस्तोत्रम्। अङ्गारकः शक्तिधरो लोहिताङ्गो धरासुतः। कुमारो मङ्गलो भौमो महाकायो धनप्रदः। ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः। विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः। सामगानप्रियो रक्तवस्त्रो रक्तामलेक्षणः। लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः। रक्तमाल्यधरो हैमकुण्डलो ग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। ऋणं च तस्य दौर्भाग्यं दारिद्र्यं च विनश्यति। धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमाम्। वंशोद्योतकरं पुत्रं लभते नात्र संशयः। योर्चयेदह्नि भौमस्य मण्डलं बहुपुष्पकैः। सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्। इति श्रीस्कन्दपुराणे अङ्गारकस्तोत्रं सम्पूर्णम्।